नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डं 12 सर्गः। करसन्नाहः। एवमादर्शितशूरः शूर्पणख्याकरस्तदा उवाच रक्षसां मध्ये करतरं वचः। तवावमानप्रभवः क्रोधोऽयमतुलो मम न शक्यते धारयितुं लवणाम्बयिवोत्थितं न रामं गणये वीर्याद् मानुषं क्षीणजीवितम् आत्मदुच्चरितै प्राणान् हतो योऽद्य विमोक्ष्यति। बाष्पसंह्रियतामेषः सम्भ्रमच्च विमुच्यताम् अहं रामं सह भ्रात्रा नयामि यमसाधनं। परश्वतगतस्याद्य मन्दप्राणस्य संयुगे रामस्य रुधिरं रक्तम् उष्णं पास्यसि राक्षसी। सा प्रकृष्टा वच श्रुत्वा करस्य वदनाच्युतं प्रशंस पुनर्मौर्क्याद् भ्रातरं रक्षसां वरं। तया परुषितः पूर्वं पुनरेव प्रशंसितः अब्रवीद्दूषणं नाम करसेनापतिं तदा। 14 सहस्राणि मम चित्तानुवर्तिनां रक्षसां भीमवेगानां समरेष्वनिवर्तिनां नीलजीमूतवर्णानां घोराणां क्रूरकर्मणां लोकहिंसाविहाराणां बलिनाम् उग्रतेजसां तेषां शार्दूलदर्पाणां महास्यानां महौजसां सर्वोद्योगमुदीर्णानां रक्षसां सौम्यकारय। उपस्थापय मे क्षिप्रं रतं सौम्यधनूंषि च शरां चित्रां च खड्गां च शक्ति च विविधाशिताः। अग्रे निर्यातुमिच्छामि पौलस्त्यानां महात्मनां वदार्थं दुर्विनीतस्य रामस्य रणकोवितः। इति तस्य ब्रुवाणस्य सूर्यवर्णं महारथं सदश्वै शबलैर्युक्तम् आचचक्षेतदूषणः। तं मे ऋषिकराकारं तप्तकाञ्चनभूषणं हेमचक्रमसम्बादं वैडूर्यमयकूबरं मत्स्यै पुष्पै द्रुमै शैलैः चन्द्रसूर्यै च काञ्चनैः मङ्गलै पक्षिशङ्कैश्च दाराभिरभिसंवृतं। त्वजनिस्त्रिंशसम्पन्नं किङ्किणीकविराजितं शतश्वयुक्तं सोमर्षाद् आरुरोहकरोरथं। निशाम्य तुरतस्तं तं राक्षसा भीमविक्रमाः तस्तु सम्परिवार्यैनं दूषणं च महाबलं। करस्तु तान् महेश्वासान् घोरवर्मायुधध्वजान् निर्यादेद्यब्रवीदृष्टः रतस्त सर्वराक्षसान्। ततस्तद्राक्षसं सैन्यं घोरवर्मायुधध्वजं निर्जगाम जनस्थानाद् महानादं महाजवम्। मुद्गरैः पट्टिशैः शूलैः सुतीक्ष्णैश्च परश्वतैः खड्गैः चक्रैः च हस्तस्थैः भ्राजमानैश्च तोमरैः शक्तिभिः परिगैर्घोरैः अतिमात्रैश्च कार्मुकैः गदासि मुसलैर्वज्रैः गृहीतैर्भीमदर्शनैः राक्षसानां सुघोराणां सहस्राणि 14 निर्यातानि जनस्थानाद् करचित्तानुवर्तिनां। तामस्त्वभिद्रवतो दृष्ट्वा राक्षसान् भीमविक्रमान् करस्यापि रथः किञ्चित् जगाम तदनन्तरं। तदस्तान् शबलान् अश्वान् स्तप्तकाञ्चनभूषितान् करस्य मतिमाज्ञाय सारथिः समचोदयन्। सचोदितो रथः शीघ्रं करस्य रिपुगादिनः शब्देनापूरयामास दिशश्च प्रदिशस्तदा।
प्रवृद्धमन्युस्तु करस्वनः रिपोर्वदार्थं त्वरितो यतान्तकः असूचुदत्सारथिमुन्नतन् गणं महाबलो मेघ इवाश्मवर्षवान् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे करसन्नाहो नाम 12 सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।